मैं अहम दीप्ति किरण महेश्वरी या विधानसभायाः सदस्या निर्वाचिता अस्मि ईश्वरस्य नामना शपे यद् अहम् विधिद्वारा स्थापितं भारतस्य संविधानं प्रति सत्यश्रद्धां निष्ठां च रक्षिष्यामि अहम् भारतस्य प्रभुताम् अखण्डतां च अक्षुणां रक्ष्यामि यत् पदं च अहम् गृह्णामि तस्य कर्तव्यानां श्रद्धापूर्वकं निर्वहणं करिष्यामि भारत माता की जय श्री देवी सिंह शेखावत 81